इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। छत्तीसगढ़ राज्यस्य प्रथमचरणीय विधानसभा निर्वाचनस्य मिजोरम राज्यस्य एकचरणीय मतदानस्य च सर्वाः सज्जताः सञ्जाताः सन्ति। सूचनायुक्तेन हीरालाल समरिया इत्यनेन अद्य मुख्य सूचना आयुक्तत्वेन पदभारग्रहणस्य संकल्पं स्वीकृतम्। गतरात्रौ मलेशिया देशस्य विदेशमन्त्री जम्ब्री अब्दुल कादिरः नवदिल्ल्यां प्रथम भारतयात्रायै सम्प्राप्तः। ऋतुविज्ञान विभागेन आगामी दिनद्वयं यावत् केरलायां तमिलनाडु पुदुच्चेरी करैकलेषु च अतिवृष्टेः संभावना ख्यापितास्ति। अपि च चतुरंग क्रीडायां आर वैशाली विदिता गुजराती च यूके देशे फिडे ग्रैंड स्विस वुमेन्स एंड ओपन इति उपाधिं प्राप्तवत्यौ। उभे अपि आगामि वर्षस्य एप्रिल मासे कनाडा देशे भविष्यमाणायां प्रतिष्ठितायां कैंडिडेट इत्याख्यायां स्पर्धायां प्रतिभागित्वं कर्तुं प्रभवतः। अथ वार्ताः विस्तरेण। मिजोरम प्रदेशे एकचरणीय विधानसभा निर्वाचनार्थं सर्वेषु 40 निर्वाचनक्षेत्रेषु प्रथमचरणीय निर्वाचनाय छत्तीसगढ़े 20 विधानसभा निर्वाचनायै च श्वः मतदानं भविष्यति। भारतीय निर्वाचनायोगेन मुख्य निर्वाचन पदाधिकारिभ्यः निर्देशो दत्तः यत् प्रत्येकं मतदानकेन्द्रम् आश्वासित न्यूनतम सुविधाभिः सुसज्जितं भवतु इति। भारतीय निर्वाचनायोगेन पेयजलं, प्रतीक्षालयं, जल सुविधायुक्तं शौचालयं, सर्वेषु मतदान केन्द्रेषु प्रकाशस्य व्यवस्था च प्रदातुं निर्देशो दत्तः। तेन उक्तं यत् भूतलस्य उपरि मतदान केन्द्रैः सह विकलांगजनेभ्यः, वरिष्ठ नागरिक निर्वाचकेभ्यश्च रैंप इत्याख्यायाः सोपानसरण्यः स्थापिताः भविष्यन्ति। भारतीय निर्वाचनायोगेन मुख्याधिकारिभ्यः, जनपद निर्वाचन पदाधिकारिभ्यश्च निर्देशो दत्तः यत् ते प्रत्येकस्मिन् मतदान केन्द्रे स्थायिरूपेण सोपानसरणिः, आधारभूत संरचनाश्च निर्मातुं प्रयत्नशीलाः भवेयुरिति। तत्र इत्यपि उक्तं यत् दिव्यांगेभ्यः, वयोवरिष्ठ निर्वाचकेभ्यश्च चक्रपद आसन्दिकाः अपि प्रदत्ताः भवन्त्विति। निर्वाचकैः सह आगन्तृभ्यः बालेभ्यः प्रशिक्षित परिचारिकया सह क्रेचाख्यस्य बालप्रकोष्ठस्यापि सम्यक् व्यवस्थापनं सुनिश्चितं कर्तुं भारतीय निर्वाचनायोगेन निर्देशो दत्तः अस्ति। सूचनायुक्तेन हीरालाल समरिया इत्यनेन अद्य मुख्य सूचना आयुक्तत्वेन पदभारग्रहणस्य संकल्पं स्वीकृतम्। श्री समरिया अधुना यावत् केन्द्रीय सूचना आयोगे सूचना आयुक्तरूपेण कार्यं कुर्वन् आसीत्। अस्मिन् अवसरे उपराष्ट्रपतिः जगदीप धनखड़ः, प्रधानमंत्री नरेंद्र मोदी, कार्मिक राज्यमंत्री डॉक्टर जितेंद्र सिंह च उपस्थिताः आसन्। मलेशिया देशस्य विदेशमन्त्री जम्ब्री अब्दुल कादिरः नवदिल्ल्यां गतरात्रौ प्रथम भारतयात्रायै सम्प्राप्तः। नवम्बर मासस्य 5तः 8 दिनाङ्कपर्यन्तस्य निर्धारितस्य अस्य भ्रमणस्य उद्देश्यं द्वयोः देशयोः मध्ये वर्धितां सामरिक सहयोगस्य सुदृढीकरणं वर्तते। श्री कादिरः श्वः राष्ट्रिय राजधान्यां नवदिल्ली नगरे डॉक्टर एस जयशंकरेण सह षष्ठस्य भारत मलेशिया संयुक्तायोग सभायाः सह आध्यक्षमपि करिष्यति। विदेश मन्त्रालयेन विज्ञप्तौ उक्तं यत् उपवेशनेऽस्मिन् मलेशिया देशेन सह राजनैतिक, रक्षा, सुरक्षा, आर्थिक, व्यापार, निवेश, स्वास्थ्यं, विज्ञानं, प्रौद्योगिकी, संस्कृतिः, पर्यटनं, जनानां कृते च क्षेत्रेषु वर्धितायाः सहभागितायाः प्रगतेः समीक्षा भविष्यति। जनसम्पर्कः तथा च परस्परहिताधारितेषु क्षेत्रीय बहुपक्षीय विषयेष्वपि चर्चा करिष्यते। भ्रमणस्य आधिकारिक यात्रासूचौ श्वः उपराष्ट्रपति धनखड़ेन सह मेलनं, तदनन्तरं हैदराबाद सदने विदेशमन्त्रिणा एस जयशंकरेण सह संवादोऽपि भविष्यति। विदेश मन्त्रालयेन उक्तं यत् एतस्य भ्रमणस्य महत्वपूर्णं कूटनीतिकं च महत्वं वर्तते, यतः भारत मलेशिया देशयोः विद्यमान सम्बन्धान् सुदृढीकरणेन सह अत्र परस्परहितानां विविध द्विपक्षीय विषयेष्वपि चर्चां कर्तुम् अवसरः प्राप्यते।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। ऋतुविज्ञान विभागेन आगामी दिनद्वयं यावत् केरलायां तमिलनाडु पुदुच्चेरी करैकलेषु च अतिवृष्टेः संभावना ख्यापिता वर्तते। अद्य रायलसीमायां दक्षिण कर्णाटके अपि अतिवृष्टेः संभावना वर्तते। ऋतुविज्ञान विभागेन ख्यापितं यत् पश्चिमी विक्षोभेन स्वस्तनादारभ्य पश्चिमी हिमालय क्षेत्रं प्रभावितं भविष्यतीति संभावना वर्तते। अनेन आगामी 7 दिवसावधौ अंडमान निकोबार द्वीप समूहस्य विभिन्न स्थानेषु अतिवृष्टेः संभावना वर्तते इत्युक्तमस्ति। राष्ट्रीय राजधानी क्षेत्र दिल्ली राज्यं घनिष्ठेन धूम्रेण आच्छादितमस्ति। वायु गुणवत्ता च गंभीरतमवर्गे स्थिता अस्ति। केन्द्रीय प्रदूषण नियंत्रण मंडलेन उक्तं यत् वायु गुणवत्ता सूचकाङ्कः मध्याह्ने 12 वादने 35.4 अंकितो अभवत्। दिल्ली नगरस्य लोकनायक जयप्रकाश नारायण चिकित्सालयस्य चिकित्सा निदेशकः डॉक्टर सुरेश कुमारः अवदत् यत् विगत दिनद्वयेषु वायु गुणवत्ता सूचकाङ्कः अतीव तीव्रगत्या वरिवर्धमानोऽस्ति। चिकित्सा आपत्कालश्च वर्तते। सः अवदत् जनाः निश्वासकष्टं, कण्ठवेदना, श्वसनपीडा, कासः, नेत्रेषु ज्वलनानुभूतिः, अस्थैर्यादि कष्टैश्च आक्रान्ताः चिकित्सालयं प्रति आयान्तः सन्ति। डॉक्टर कुमारः अवदत् प्रतिदिनं 25 30 यावत् रोगिणः लोकनायक जयप्रकाश नारायण चिकित्सालयस्य आपत्कालीन विभागम् आगच्छन्ति। सः अवदत् जनाः केवलम् आत्मनः नियमान् सम्पाल्य एव आत्मरक्षां कुर्वन्तः सन्तीति। चिकित्सकेन परामृष्टः यत् जनाश्च मुखावरकं धारयेयुरिति। वायु गुणवत्ता प्रबन्धन आयोगेन CQM इत्यनेन ह्यस्तनीयायाः वायु गुणवत्तायाः अग्रे क्षतिं निवारयितुं सम्पूर्णे राष्ट्रीय राजधानी क्षेत्रे ग्रेड रिस्पॉन्स एक्शन प्लान इत्यस्य 4th चरणस्य आह्वानं तत्काल प्रभावेण कर्तुं निर्णयः कृतः। वायु प्रदूषण कारणात् दिल्ल्याम् अस्य मासस्य 13 दिनाङ्कतः 20 दिनाङ्कं यावत् समविषम वाहन संख्याधारेण वाहन संचालन प्रणाल्याः पालनं भविष्यति। दिल्ल्याः पर्यावरण मन्त्रिणा गोपाल रायेन सूचनैषा प्रदत्ता। भारतीय वायुसेनायाः विशेषः विमानं C-30-100 ह्यः नेपालं सम्प्राप्तम्, यस्मिन् 10 कोटि रूप्यकाणाम् आपत्कालिक साहाय्य सामग्रीणां प्रथमक्षेपः आसीत्। क्षेपेऽस्मिन् उष्णवस्त्राणि, शिविर निर्मापक वस्तूनि, आवश्यकीयानि औषधानि, चिकित्सा साधनानि च सन्ति। काठमाण्डौ स्थितेन भारतीय दूतावासेन विज्ञप्तौ उक्तं यत् आपत्कालीन साहाय्य सामग्रीणां प्रथमं भारवाहकं वैमानिकयानं नेपालगंज नगरं सम्प्राप्तम्। भारतीय राजदूतः नवीन श्रीवास्तवः नेपालस्य उपप्रधानमन्त्रिणे, रक्षामन्त्रिणे च पूर्ण बहादुर खड्का इत्यस्मै साहाय्य सामग्रीम् अर्पितवान्। अन्ते क्रीडावार्तायां चतुरंग क्रीडायां आर वैशाली गतरात्रौ यूके देशस्य आइल ऑफ मैन क्रीडायां मंगोलिया देशस्य वत्खु याग मोंगटुल इत्यमुं विरुध्य अन्तिम परिक्रमस्य क्रीडायां सममूल्यतां प्राप्तवती। विदिता गुजराती च सर्बिया देशस्य अलेक्जेंडर प्रेडके इत्यस्य उपरि विजयं प्राप्य अस्यां स्पर्धायां 7मं विजयं प्राप्तवती। ओपन इत्याख्ये खण्डे च शीर्षस्थानं सा प्राप्तवती। अनेनैव सह उभे अपि आगामी वर्षस्य एप्रिल मासे कनाडा देशे भविष्यमाणायां प्रतिष्ठितायां कैंडिडेट इत्याख्यायां स्पर्धायां प्रतिभागित्वं कर्तुं प्रभवतः इति वार्ताः।